नमः गुरुभ्याय स्वाहा। ॐ विष्णुरोक्तस्यादन्तः अस्मिन् मासि शुक्लां पक्षे दशमी तिथौ मंगल कामनार्थ शांति दुर्कामना मनगता विशद सिद्धि लाभ कामनार्थ दीर्घायु कामनार्थ सपरिवार सुख शांति कामनार्थ ओम नमः गणाय स्वाहा। ओम गणाय स्वाहा। ओम पदकन्यस्तु जद्वरि सर्वपापहरं शुभं गृहचमनीयं त्वं मया भक्ता निवेदितं वेदं अचमनीयम् ओम नमः गणाय स्वाहा। ॐ कलाप्राय मकलातिकेशरलिकुलः बहुदुरेकं शङ्खं चक्रं कृपाणः त्रिशूलकं विक्यौरं वराहारुधीरवन्तं त्रिनेत्रं शिरासगन्धाधीरुदं त्रिभुवनौनिकलवयरं तेजस्याय प्रीमितं ध्यानित्यं दुर्गं नमः। ॐ नमः श्री श्री दुर्गाय स्वाहा। ॐ नमः श्री श्री दुर्गाय स्वाहा। ॐ नमः श्री श्री दुर्गाय स्वाहा। ॐ भू स्वाहा। ॐ भूर्भुवः स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। नमः गायत्री देवी स्वाहा। ॐ नमः गायत्री देवी स्वाहा। ॐ नमः गायत्री देवी स्वाहा। ॐ ध्याय सदा सवित्री मण्डलमध्य भारती नारायण संसृजनस्य निवृताय उरम्बनाय कराककुल्लनवन् क्रीटे हरे रमण्या बापूर्दिता शङ्खचक्रे गन्धा पुष्पे ॐ।